आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु
मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव
वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्य
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु
मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव
वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु
मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव
वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु
मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तरा यास्य वाहया अलक्ष्मीः।